ओम शमाय मम राहम नारसिंह मामनामं कमलगंजम रामाव कृष्णम सेवन बुद्धमं करिगिनेम रामाश्रमं हनुमं धर्माद्वां पूर्वगणात्मक स्वारामानमं भास्करमं प्रौढप्रतापमं अपरामं भक्तदाम्यवादं शरणमं योगमं नानाशिष्टमं अचंचलाय नमः नमस्कारमं पावयामं हम देवाय आध्यात्मकुशलाय नमः ओम सूर्ये नमः कर्मशाय नमः सच्चेतमेमं सच्चगामं सच्चगोचरमं सच्चगद्वामं सच्चरूपायमं सच्चाय नमः सच्चपराक्रमाय मञ्जनाथवायं वायुं सौद्भवाय नमः सुधे नमः स्वरूपाय नमः चित्ररूपदुतमयनाकवञ्जिताय नमः ओम सूक्ष्मदर्शनम अभ्यामं जयमं क्रांतिर्मनमं धमं जगदीशमं खमुकंतमं स्वनाथं रूपोणं रंबोष्टाय नमः ओम रं योगज्ञाय नमः योगाय नमः यज्ञम योगात् योगतत्त्वम योगवेच्छम योगकर्तम योगयोनिमं आकादिक्षकालां द्वानन्दुर्गमलोकं समसिंहम् अमितसमने नमः ओम नारायण प्रियामं विष्णुवेमं वरिष्ठमं गुरुशिष्टमं नमः वायुपुत्राय नमः बुद्धाय नमः हनुमद्धारक्षकं नमः भूमिकम्पनमं सोतात्मनमः ओम एतरागमं सुधिप्रियाय नमः नागकन्याभयध्वंसने नमः वेदपारगाय नमः वेदपारगाय नमः अक्षराय नमः पुरुषाय नमः साक्षिणे नमः ओम लोकनाथाय नमः अश्वप्रभञ्जमनन्तविक्रमं ब्रह्मचारिणे नमः इंद्रैरघुरमदधदनमधिसात्मकप्रविञ्चमं सदामानन्दमं सप्तजिह्वापरमं फलमं नवध्वानपरमं सच्चक्रामं समगायकमं षट्चक्रदानं स्वलोकाय नमः वैकृत्यमं नमः सत्ये नमः नेत्रे नमः अनन्तमङ्गलाय नमः स्वतन्त्राय नमः ओम मेकन्ये नमः समर्पयामोहाङ्गमं सर्वफलहस्ताय नमः सर्वकर्मफलप्रदाय नमः धर्माध्यक्षाय नमः धर्मफलमर्दनाय पंचविंशतिपूर्णमं तारकपरमतत्परं कृमा రెండవ కథ స్వామి యొక్క వ్రత భూలోకానికి వచ్చాడు మేక నారద మహాముని. ఈ వ్రతాన్ని కనుక ఎవరైతే ఆచరిస్తారో వాళ్ళకి సకల ఐశ్వర్యాలు కలుగుతాయి, సర్వత్రా చేయగలుగుతుంది. ఎప్పుడు చెయ్యాలి, ఎలా చెయ్యాలి అని చెప్పి మరలా కొంచెం వివరంగా చెప్పండి మహానుభావ అని చెప్పి మరలా నారద మహాముని శ్రీ మహానుభావ ఈ యొక్క వ్రతం